मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। भारतस्य प्रधानमन्त्री नरेन्द्र मोदी गोथेनबर्ग नगरं प्राप्तवान्। नेदरलैण्डस्य स्वीयां यात्रां समाप्य असौ ह्यः सायंकाले स्वस्य पञ्चदेशानां यात्रायाः तृतीयचरणे स्वीडन देशे सम्प्राप्तः। स्वीडन देशस्य स्वीयायां द्विदिवसीय यात्रायां श्रीमोदी स्वीडिश प्रधानमन्त्रिणा उल्फ क्रिस्टर्सनेन सह द्विपक्षीय वार्तां करिष्यति। तथा द्विपक्षीय सम्बन्धानां सर्वेषां पक्षाणां समीक्षा अपि करिष्यति। उभयोः पक्षयोः व्यापारः, हरित परिवर्तनं, कृत्रिम बुद्धिमत्ता, स्टार्टअप्स, सुदृढ आपूर्ति शृंखलाः, रक्षा, अंतरिक्षं, जलवायु परिवर्तनं, जनसंबन्धाश्च इत्यादिषु सहयोगस्य नूतनान् मार्गान् अन्वेष्टुम् अपेक्षा वर्तते। उभौ प्रधानमन्त्रिणौ उर्सुला फॉन डेर इलेयन इत्यनया यूरोपीय आयोगस्य अध्यक्षा सह मिलित्वा यूरोपीय उद्योग गोलमेज सम्मेलनम् अपि सम्बोधयिष्यतः, यत् प्रमुखम् अखिल यूरोपीय व्यापार मञ्चम् अस्ति। स्वस्य द्विदिवसीयायाः नेदरलैण्ड देशस्य यात्रायां प्रधानमन्त्री मोदी स्वस्य डच समकक्षीयेन सह द्विपक्षीय वार्तां कृतवान्। उभौ देशौ रक्षा महत्वपूर्ण खनिज तथा अन्येषु प्रमुख क्षेत्रेषु सहयोगं सुदृढीकर्तुं 17 सन्धिपत्राणि हस्ताक्षरितवन्तौ। उभौ नेतारौ पश्चिम एशियाई देशस्य स्थितेः तथा वैश्विक ऊर्जा आपूर्ति व्यापारस्य उपरि तस्य प्रभावस्य विषये गभीरां चिन्तां प्रकटितवन्तौ। प्रधानमंत्री नरेंद्र मोदी मे मासस्य 31 दिनांके आकाशवाण्याः मन की बात इति कार्यक्रमे देशवासस्था जनैः सह विचार विनिमयं करिष्यति। इदं हि मासिकस्य रेडियो कार्यक्रमस्य 34,100तमं संस्करणं भविष्यति। जनाः नमो ऐप इति चलदूरभाषीय तन्त्रांशे माइगो ओपन फोरम इत्यत्र अथ च 1-800-11-7800 अनेन दूरभाषा संख्या माध्यमेन च कार्यक्रमस्य विषये स्वीय प्रतिक्रियां दातुं शक्नुवन्ति। आगामि संस्करणाय परामर्शाः अस्य मासस्य 29 दिनाङ्कपर्यन्तं स्वीकृताः भविष्यन्ति। होर्मुज जलसन्ध्यां वाणिज्यिक नौकासु कृतं होर्मुज आक्रमणम् अस्वीकार्यम् इति कथयन् संयुक्त राष्ट्रसंघे भारतस्य स्थायी प्रतिनिधिः पर्वतनेनी हरीशः उक्तवान् यत् नागरिक नौकाचालकानां लक्ष्यीकरणं तथा नौवहन स्वातन्त्र्यस्य बाधा केनापि प्रकारेण न्यायोचितं न भवितुम् अर्हति इति। केंद्रीय गृह सहकारिता मंत्री अमित शाह एआई तथा डीप टेक इत्येतौ भविष्यस्य अर्थव्यवस्थायाः मुख्यस्तम्भौ इति वर्णितवान्। गुजरातस्य अहमदाबाद नगरे मिलियन माइंड्स टेक पार्क फेज 1 तथा ग्रामी सिटी कैंपस इत्येतयोः उद्घाटनं कुर्वन् सः अवदत् यत् भारतं विश्वस्य प्रत्येकस्मिन् उदयोन्मुख क्षेत्रे अग्रणी अभवत्। केंद्रीय नवीकरण ऊर्जा मंत्री प्रहलाद जोशी अवदत् यत् भारतदेशेन एकस्मिन्नेव दिने 57.204 गीगावैट परिमिता अभिलेखीय उच्च विद्युत आवश्यकता सफलतया पूरिता। एकस्मिन् निजी आंग्ल समाचारपत्रेण सह वार्तालापे श्री जोशी महोदयः उक्तवान् यत् विद्युत आवश्यकतायाः प्रायः 33% नवीकरणीय ऊर्जा स्रोतैः पूरितं। तेन उक्तं यत् भारतस्य विद्युत संरचना अधुना अधिका सुदृढा भविष्याय च सज्जा अस्ति। त्रिवेन्द्रम न्यू दिल्ली राजधानी एक्सप्रेस रेल यानस्य पृष्ठभागे जातस्य अग्निकाण्डस्य उच्च स्तरीय अन्वेषणस्य आदेशः रेल मन्त्रालयेन प्रदत्तम्। विश्व स्वास्थ्य संघटनेन इबोला महामार्याः घोषणा कृता।
कांगो लोकतांत्रिक गणराज्य तथा युगांडा देशयोः प्रस्तुतं कोरोना विषाणोः प्रकोपम् अंतर्राष्ट्रीय स्तरे सार्वजनिक स्वास्थ्य आपत्कालीन रूपेण घोषितम् अस्ति। विश्व स्वास्थ्य संघटनस्य महानिर्देशकः टेड्रोस अधानोम गेब्रेयेसस् इत्यनेन 300 संदिग्ध प्रकरणानां तथा 88 मृत्यूनां विवरणानन्तरम् एषः निर्णयः प्रदत्तः। WHO संस्थया सामाजिक माध्यमेषु प्रकाशिते सन्देशे स्पष्टतया उक्तं यत् अयं प्रकोपः कोविड-19 इति वैश्विक महामारी आपत्कालस्य श्रेण्यां न आगच्छति तथा च अन्ताराष्ट्रिय सीमाः न निरोधव्याः इति परामर्शः अपि दत्तः। स्वास्थ्य अधिकारिभिः उक्तं यत् अयं प्रकोपः इबोला विषाणोः दुर्लभेन बण्डीबुग्यो प्रभेदेन सम्बद्धः अस्ति यस्य कृते अधुना किमपि स्वीकृतम् उपचारः वा उपलब्धः नास्ति। इबोला रोगः शरीरद्रव संस्पर्शनेन प्रसारं करोति तथा च गम्भीरां प्रायः प्राणघातिनीं च व्याधिं जनयितुं शक्नोति इति वार्ताः। धन्यवादाः। शरणार्थी